हरिः ओम् श्रीगुरुभ्यो नमः. These slokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share with others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Sloka 3. Then the merciless demon Pralambasura came towards you disguised as a gopa with the evil intention of killing you, despite you having a long, powerful arm. ஸ்லோகம் 3. அப்போது கருணையற்ற அசுரன் பிரலம்பாசுரன் ஒரு கோபரை போல மாறுவேடத்தில் நீண்ட கரங்கள் கொண்ட உன்னை கொல்ல நினைத்து அணுகினான். श्रीमन्नारायणीयं दशकं 57 श्लोका 3 तावत् तावक निधन तावत् तावक निधन तावक तावक निधन तावक तावक निधन तावक तावक निधन स्पृहयालुः गोपमूर्तिः स्पृहयालुः गोपमूर्तिः स्पृहयालुर्गोपमूर्तिः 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 अदयालुः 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 स्पृहयालुर्गोपमूर्तिः अदयालुः स्पृहयालुर्गोपमूर्तिः अदयालुः स्पृहयालुर्गोपमूर्तिरदयालुः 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 तावक तावक निधन स्पृहयालुर्गोपमूर्तिरदयालुः तावक तावक निधन स्पृहयालुर्गोपमूर्तिरदयालुः तावक तावक निधन स्पृहयालुर्गोपमूर्तिरदयालुः दैत्यः प्रलम्बनामा दैत्यः प्रलम्बनामा दैत्यः प्रलम्बनामा दैत्यः प्रलम्बनामा दैत्यः प्रलम्बनामा प्रलम्बबाहुं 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 भवन्तम् आपेदे भवन्तम् आपेदे भवन्तमापेदे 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 प्रलम्बबाहुं भवन्तमापेदे प्रलम्बबाहुं भवन्तमापेदे प्रलम्बबाहुं भवन्तमापेदे दैत्यः प्रलम्बनामा प्रलम्बबाहुं भवन्तमापेदे दैत्यः प्रलम्बनामा प्रलम्बबाहुं भवन्तमापेदे दैत्यः प्रलम्बनामा प्रलम्बबाहुं भवन्तमापेदे तावक तावक निधन स्पृहयालुर्गोपमूर्तिरदयालुः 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 दैत्यः प्रलम्बनामा प्रलम्बबाहुं भवन्तमापेदे